श्रीगुरुभ्यो नमः। हरिः ओम्। आगमार्थं तु देवानां गमनार्थं तु रक्षतां कुरुघण्टारवन्नित्यं देवताक्वानलाञ्छनम् एष रक्षोहर श्रीमान् सर्वासुरविरासनः अनेन घण्टामभ्यर्थवादयेत्तां मनोहरम्। देहो देवालयः प्रोक्तो देवो देवस्सदाशिवः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत्। उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकविद्यिकाविरतिस्तम्भैश्च हैमेषुभिः द्वारैश्चामरतराजहितैः शोभावैः मण्डितैः तत्रान्यैरविचित्रहङ्गसवति प्रोद्भासति स्वस्तिः। मुक्ताजालविलम्ब्रमण्डपैः वज्रैश्च सोपानकैः नानारत्नविनिर्मितैश्च कलशैरत्यन्तरोभावकं माणिक्योज्ज्वलदीपदीप्तिरचितैः लक्ष्मीविलासात्परं ध्यायेर्मण्डपमर्चनेषु कलशैः एवमिदं साधकः। मंडपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीवः धात्रेर्मविधात्रेर्मः दक्षिणद्वारे द्वारश्रीवः चण्डायर्मः प्रचण्डायर्मः पश्चिमद्वारे द्वारश्रीवः जजायर्मः जजायर्मः उत्तरद्वारे द्वारश्रीवः शङ्खनिधजेर्मः पुष्पनिधजेर्मः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्मा द्यशेषगुरुपारम्पर्यक्रमेण स्वगुरुपादाम्बुजं यावत्तावत् प्रणौमि। आसनं तस्या पृथिव्याः मेरुपृष्ठ ऋषिः सुतलं छन्दः पूर्वो देवता आसने वियोगः पृथ्वीत्वया धृतालोका देवीत्वं विष्णुना धृता पञ्चधारयमान् देवी पवित्रं गुरुडासनं कूर्मासनाय नमः। अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शम्भुर्वाचना ये कृष्णदमष्टमहाकाया कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुमर्हसि अपक्रामन्दो भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे। ओं क्षं रं लं यं वस्त्राय फट। ओं गुरुभ्यो नमः। गङ्गणपतये नमः। दुर्गायै नमः। क्षं क्षेत्रपालाय नमः। संसरस्वत्यै नमः। ॐ परमात्मने नमः। प्रणवस्य परब्रह्मर्षिः दैवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जलः ॐ तपः ॐ सत्यम्। ओमापोज्योतिर्सोदं ब्रह्मभूद्भुवस्वरोम्। ओं नमो नारायणाय। गंगाद्या सर्वतीर्था सन्निहिता सन्तु श्रीगंगे श्रीभागीरथी तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञमतते दैवी स्वस्तिरस्मः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्निगातु भयशतं छन्दोऽस्तु द्विपदे छञ्चतुष्पदे। ओं शान्तिः शान्तिः शान्तिः। आत्मशरीरशुद्धिरस्तु। कलशार्चनं करिष्ये। कलशस्य मुखे विष्णुकण्ठे रुद्रसमाहिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्थिताः कुक्षौ दुराग्रा सर्वे तत्तद्वीपा वसुन्धराः ऋग्वेदोऽथ यजुर्वेदस्सामवेदो ह्यतृणः अङ्गैश्च सगिरा सर्वे कलशं समाहिताः। अत्र गायत्री सावित्री शान्तिष्टकरी तथा आयान्तु मम देहस्य ऋतक्षयकारकाः सर्वे समुद्राश्रितस्तीर्थानि ददानदाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्यो नमः। ध्यान आवाहनादिषोडोपचारपूजा समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालमाधारं शङ्खन्निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं ऋषीभव ठम् अमृतीभव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुग्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात्। पाञ्चजन्यायुग्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात्। पाञ्चजन्यायुग्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात्। त्रैलोक्यां यानि तीर्थानि वासुदेव स्नाज्यः शङ्खे तिष्ठन् राजेन्द्र तस्मात् शङ्खं प्रबोधयेत्। त्वं पुरा सागरोत्पन्नोष्टिना विदधक्रे तद्भादेवानि नारीणां विषीद्यन्ते सहस्रदा तव नादेन पादाले पाञ्चजन्यमोऽस्ते विलयं यान्ति पापानि भवद्भास्करोदये दर्शनादेव शङ्खस्य किं पुनः स्पर्शनेन तु नत्वा रङ्गङ्ग्रे कृत्वा मन्द्रैरैवैष्णवीः स्नावेद गोविन्दं तस्य पुण्यपरन्तकं शङ्खतीर्थं कलशोदकेन क्षिप्य देवस्य मूर्तिस्त्रिप्रोक्ष्य पूजोपकरणं सम्प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्थितं तोयं भावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्मात्यायुधं दहेत्। आत्मने नमः। अन्तरात्मने नमः। परमात्मने नमः। गन्धपुष्पाक्षरा धूपदीपनैवेद्यनमस्कारादि सर्वोपचारपूजा समर्पयामि। बोधिपदेविरूपस्त्वं कर्मसाक्षी विघ्नकृते यावत् कर्मसमाप्तिः स्यात् तावत्त्वं सुस्थिरो भव। दीपाधारचन्द्राय नमः। महालक्ष्मी नमः। सर्वेषु पूजा समर्पयामि। बोधिपदेविरूपस्त्वं कर्मसाक्षी विघ्नकृते
यावत् कर्मसमाप्तिः स्यात् तावत् सुस्थिरो भव दीपाधारयन्त्राय नमः ॐ अद्य पूर्वोच्चरित एवं गुणविशेषणविशिष्टायां शुभतिथौ करिष्यमाणकर्मणः निर्विघ्नेन प्रथमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये हस्ते दूर्वाक्षदां गृहीत्वा गणपतिं ध्यायेत् ॐ गणानां त्वा गणपतिं भवामहे कविं कवीरौपमश्रवस्त्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रन्वन्नोदिविस्तीर्थसादनम् ॐ भूः गणपतिमावाहयामि ॐ भुवः गणपतिमावाहयामि ॐ सुवः गणपतिमावाहयामि ॐ भूर्भुवस्वः श्रीमन्महागणपतिम् आवाहयामि आवाहितमहागणपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादाग्नयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आवरणं समर्पयामि गन्धपुष्पाक्षरां समर्पयामि नवपूजां करिष्ये ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनां पूजां समर्पयामि धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि ॐ धूरसि धूर्वधूर्वन्तन्तन्धोर्भजं भजन्धोर्वामस्त्वं देवानामसि तस्मेदम्बप्रजं दुष्टं देवभूतमवहृतमसि धूपमाघ्रापयामि साज्यन्द्रवत्संयुक्तमर्निहा योजनमया दीपं ग्रहाणदेवेशात् विलोकिर्विनावः उद्दीप्तस्वदातरेणोर्नरतमव पशुकष्टमह्यमावः जीवनं च दिशो दिशा दीपं दर्शयामि नैवेद्यार्थे ॐ विश्वाक्तर्षिः गायत्री छन्दस्विता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमिः धियो यो न प्रवर्यात् ठम् अमृती भव सत्यं त्वत्तेन परिषिञ्चामि महागणपतये महानैवेद्यार्थे इदं कदली फलन्दमहानैवेद्यनिवेद्यामि तत्सदमृतमस्तु अमृतोपस्रमदे स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिगृह्यतां मध्ये मध्ये अमृतवाणीयं समर्पयामि समर्पित कदलीफलन्दमहानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजनार्थे पुष्पाक्षरां समर्पयामि सकलाराधनैस्वर्तितम् अस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् ॐ क्षेत्रस्य पतिनापतिं हितेने प्रतिदामसि कामश्वं कोशधित्वा सलोकणातीर्षे क्षेत्रवालाय नमः ॐ वास्तोष्टे प्रजानीः स्मान् स्वापेशो अरमेवो भवानः यत्त्वेव हे प्रतिनन्दोजुहस्वसन्न एतद्विपदेशं चतुष्पदे वास्तोष्प्रजये नमः गणपतिक्षेत्रपाल वास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि समस्तकार्यं निर्विघ्नं कुरु ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदश्च विकटो विघ्नाढ्यो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशी तानि नामानि यः पठे सूर्याद्भि विद्यारम्भे विवाहेर्प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य निराजिते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तये ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्यजा प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे प्रदक्षिणे महामेरो दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरस्य उत्तरायणे वसन्तऋतौ वैशाखमासे शुक्लपक्षे अद्य चतुर्दश्यायां तिथौ वासरस्तु भौमवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ ममोपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकथा जनित्वा केनापि पुण्यकर्मविशेषण इदानीं तदमनुष्ये द्विजन्मविशेषं प्राप्तवतोः अद्यदिने सेवाकर्तॄणाम्
प्रतीकराजनावधेयस्य उत्तराषाढानक्षत्रे मकरराशौ जातस्य घनश्यामशर्मणः उत्तराभाद्रानक्षत्रे मीनराशौ जातस्य मञ्जुलानां याः शुभनक्षत्रे शुभराशौ जाता याः यक्षितानां याः ज्येष्ठानक्षत्रे वृश्चिकराशौ जाता याः हरियप्पगौडनामधेयस्य पुष्यानक्षत्रे कर्काटकराशौ जातस्य चन्द्रावतीनां याः रेवतीनक्षत्रे मीनराशौ जाता याः सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्य अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रपुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रिय ज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापान स्वर्णस्तेयगुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेद धान्यरौप्य पुरस्तेज शूद्रप्रेष्यत्व अन्त्यहीनसख्य सुतत्याग दारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषण क्षेत्रहरणादि आतताजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्वविघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादिनिषिद्धभक्षण निमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मकश्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमान वर्तिष्यमाण समस्तरोगापीडापरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाणकर्मणः अतिशयफलसिद्ध्यर्थं परे कृत क्रियमाण करिष्यमाण सकलमन्त्रतन्त्रयन्त्रौषध विषचूर्णप्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रयनिवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्र धनधान्य तेजोलक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव अयनोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रहपूर्णप्रसादसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् आचार्यमुखेन अतिरुद्रमहायाग महाप्रायश्चित्त मंगलशिवाराधनं कर्म करिष्ये। ॐ भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं वाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानवशिष्यम्
अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि तमन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वजिरजमेष्यति सर्वं जगदिदं त्वजि प्रत्येति त्वं भूपिरापो नलो निलो नभः त्वं चत्वारिवा अक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरों गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तमनुस्वरूपं ज्ञानस्वरूपं एवं ध्यायते यो नित्यं स योगी योगिनां वरः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो हिरण्यपाशमेसे तान्दे दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्तिञ्जनाय ऋषीमते पथीनां पतये नमो नमो मद्भृशाय व्याधिनेन्नादां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ति जगतां पतये नमो नमो रुद्राय तथापिते क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्यतानौषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते वत्तीनां पतये नमो नमः स्नमिताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनीनां पतये नमो नमः कुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो पञ्चते परिपञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचराजारण्यानां पतये नमो नमस्त्रिकाभिभ्यो विभागुंसद्भ्यो उष्णतां पतये नमो नमो सुमभ्यो नक्कञ्जरद्भ्यः प्रकन्तानां पतये नमो नम उष्णीषिणे गिरिचराज कुलुञ्चानां पतये नमो नम इषुमभ्यो धन्वाविभ्यश्च वो नमो नमः आतन्तालेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च जानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽष्टपतिभ्यश्च वो नमः नमः व्याधिभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुंहतेभ्यश्च वो नमो नमो गृच्छेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च
नमो नमो गणेभ्यो गणपतिभ्यश्च नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च नमो नमो रथिभ्यो रथेभ्यश्च नमो नमो रथेभ्यो रथपतिभ्यश्च नमो नमः सेनाभ्यस्तेनानिभ्यश्च नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च नमो नमस्तक्षभ्यो रथकारेभ्यश्च नमो नमः कुलालेभ्यश्चन्मारेभ्यश्च नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च नमो नमः ईशुकृद्भ्यो धन्वकृद्भ्यश्च नमो नमो मृगजुभ्यश्वनिभ्यश्च नमो नमश्वभ्यश्वपतिभ्यश्च नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च विद्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो विदिशाय च शिपिपिष्टाय च नमो मीढुष्टमाय च सुमते च नमो अप्रस्वाय च वामनाय च नमो बृहते च ऋषीजसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवे च विराय च नमः शीघ्रिजाय च शीघ्राय च नमः ऊर्जाय च वस्तुञ्जाय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च अपगर्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः कुर्वण्याय च खल्याय च नमः स्तोभ्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूलाय च वभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिर्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च मोदन्दुभ्याय च हरण्याय च नमो विष्णवे च प्रभृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुचिपते च नमस्ते कृष्णे समेतायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कात्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रिजाय च सत्याय च नमो वात्याय च वेत्रिजाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हुन्द्रे च हनीयसे हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कोल्याय च नमः भाग्याय च भाग्याय च नमः प्रतरणाय च उत्तरणाय च नमः आदार्याय च आद्याय च नमः शुष्प्याय च धेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरण्याय च प्रवक्ष्याय च नमः पिगुंसिताय च क्षयणाय च नमः कवर्दिने च पुरस्पदे च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः कात्याय च गत्परेष्ठाय च नमो श्रुह्याय च निवेश्याय च नमः पागुंभव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्जाय च शून्याय च नमः पर्ण्याय च पर्णशब्द्याय च नमोपकुलमाणाय च भिघ्नते च नमः आखिलते च प्रक्षिलते च नमो वह्येतेभ्यो नमो विक्षीणतेभ्यो नमो गृह्णतेभ्यो नमः आयतेभ्यो नमः आमीकेभ्यः ॐ शान्तिः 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 ॐ सहस्राणि सहस्रधा बाहुकोस्तव हेतजः तासामीशानो भगवः पराजीनामुखायुधि ॐ साम्बुसदाशिवरुद्राय नमः ॐ भूद्भुवस्वरोम् आवाहयामि आवाहित साम्बुसदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयवाचमनीं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उदोत इषवे नमः नमस्ते
नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यागतिषु शिवतमाजं भूतते घटो शिवाचरुद्याजातपदजातोरुद्रमणया याते रुद्रशिवा तनूरघोरापापकाशिनी जानस्तनुवासन्तमया गिरिशन्ताभिचाकशीः यागिषुं गिरिशन्तहस्ते विमर्शस्तवे शिवाङ्गिरित्कृताङ्कुरुवायुं पुरुषं जगते शिवेन वचसा त्वा गिरिशाच्छावराविरे यथा नः सर्वविज्जगदचक्ष्मकुं सुमना असते अध्यबोधदधि भक्ता प्रथमो नैव्योऽभिषक् अहेयश्च सर्वाण्यम्भयन् सर्वास्तजातु धान्यः असौ यस्ताम्रो अरुणपतमभ्रस्वमङ्गलः ये सेवागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशाखुम्भेण ईमहे असौ यो सर्पनीलग्रीको विलोहितः उतैनं गोपा अविषन्नदर्शन्नुदहार्यः उतैनं विश्वाभूतानि सृष्टोर्गणयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीधुषे अथो ये अस्य तत्त्वादोषं तेभ्यो कर्णवः नमं च धन्वनस्तु उभयोरात्मयोज्याम् याश्च ते हस्त इशवत्पराता भगवो वपा अवदत्य धनुष्पदं सहस्राक्षसतेषु धे निषेर्यशुल्यानां मुखादिपोनस्तु मनाभव इद्यन्धनुः कपर्दितो विशल्लो बाणपागुम् उता अनेकं तस्येषव आपुरस्य निषङ्गतिः याते हेतुर्मेषुष्टवहस्ते बभूवते धनुः दास्मानुष्टदस्त्वजक्ष्मया परिभुजा नमस्ते अस्ताजुधाजानादुदाजिदृष्टवे उभाभ्यां तदे नमो बाहुभ्यां तवधन्वने हरिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषु दुःस्थपारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्येषां नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्त्रिञ्जराय श्रीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीदिने पुस्तानां पतये नमो नमो भवस्य हेत्ते जगतां पतये नमो नमो रुद्राजातताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिताय वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते वस्तीनां पतये नमो नमः कृष्णगीताय धावते सत्त्वनां पतये नमः नमस्तः विद्याभिराभ्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन इषुधिपते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निषेदवे परिजनायारण्यानां पतये नमो नमः सृकाभिभ्यो जिघाकुंसभ्यो वक्ततां पतये नमो नमो शिवभ्यो नक्सञ्जरभ्यः प्रगन्तानां पतये नमो नमः पुष्णीषिणे गिरिचराय कुरुञ्जानां पतये नमो नमः इषुमभ्यो जन्माभिभ्यश्च नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च नमो नमः आयच्छद्भ्यो विनदद्भ्यश्च नमो नमो स्थिरभ्यो विद्यद्भ्यश्च नमो नमः आसीनेभ्यश्च जानेभ्यश्च नमो नमः स्तभ्यो जाग्यभ्यश्च नमो नमः तिष्ठभ्यो गावभ्यश्च नमो नमः स्तभाभ्यः सभापतिभ्यश्च नमो नमो अश्वेभ्योऽष्टपतिभ्यश्च नमः नमः आब्जाधिनेभ्यो विद्यन्तेभ्यश्च नमो नमः उगणाभ्यस्त्रगुंहतेभ्यश्च नमो नमः कृच्छेभ्यो कृच्छपतिभ्यश्च नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च नमो नमो गणेभ्यो गणपतिभ्यश्च नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च नमो नमो रथिभ्यो रथेभ्यश्च नमो नमो रथेभ्यो रथपतिभ्यश्च नमो नमः सेनाभ्यस्तेनादिभ्यश्च नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च नमो नमस्तक्षभ्यो रथकारेभ्यश्च नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च नमो
नम इषुकृभ्यो धन्वकृभ्यस्तवो नमो नमो मृगयुभ्यस्तनिभ्यस्तवो नमो नमश्वभ्यस्तपदिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शिबिकण्ठाय च नमः कवर्धिने च विद्युक्तकेशाय च नमः सहस्राक्षाय च शत्रुन्वने च नमो गिरिशाय च शिबिरिष्टाय च नमो वीरुष्टमाय च शुभने च नमो ह्रस्वाय च नमापदाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अद्विजाय च प्रथमाय च नमः आसवे चादिवाय च नमः शीघ्रिजाय च शीभ्याय च नमः भूम्याय च वस्पन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अकण्ठाय च नमो जघन्याय च बुद्धिजाय च नमः स्तोभ्याय च प्रतिकविजाय च नमो जाम्याय च क्षेम्याय च नमः उर्वैर्याय च हल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वन्मिने च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दभ्याय च हनन्याय च नमो दुष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुचिमते च नमः तीक्ष्णेषवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पक्षाय च नमः कात्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो राज्याय च वैशन्ताय च नमः कोप्याय च वृक्षाय च नमो वृक्षाय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईघ्रयाय च तप्याय च नमो वात्याय च रेष्मियाय च नमो वात्पव्याय च वाक्सुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आकार्याय च लाज्याय च नमः शस्याय च धेन्याय च नमस्ते कत्याय च प्रवाक्ष्याय च नमः कीर्ण्याय च प्रपथ्याय च नमः किगुंभिलाय च क्षदणाय च नमः कर्दिने च पुरस्पदे च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काच्याय च कक्वरेष्ठाय च नमो कृतय्याय च निवेष्टाय च नमः वागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोक्याय च लक्ष्याय च नमः ऊर्व्याय च सोम्याय च नमः पर्याय च पन्नसब्जाय च नमो भगवानाय च नमः आवर्ते च प्रत्यय सुम्नपुष्पेते अस्तु रक्षाजनो धिजनश्चन्मयच्छद्विबर्हाः तु हि श्रुतङ्गत्तसदैवानं मृगन्नभीमपुपहत्वमुग्रं विराजमित्रे रुद्रस्तमानो अन्यन्त्रे अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा भगवद्भ्यस्परश्वमेभ्यस्तोकाय तमयाय वदय मेधुष्टमशिवतमशिवोदस्तुमनाभव परमे
पृष्ठ आयुधं वदान आदविनाकं विद्गदागहे विकिरीटविलोहितनमस्ते अस्तु भगवः शास्त्रे सहस्रगं हेततो निजमस्मन्निरबन्धुताः सहस्राणि हेतुः तातामीशानो भगवः पराजेकाहे सहस्राणि सहस्रकोरे रुद्राभिभूम्याम् एषागं सहस्रयोजने भगवानि नमस्ते अस्मिन् महत्त्वन्नवे अन्तरिक्षे धवाभे नीलग्रीवाश्रितिकण्ठाः सर्वा अभक्समादाः नीलग्रीवाश्रितिकण्ठादिवं रुद्रा उपश्रिताः ये वृक्षेषु वृत्तिञ्जता नीलग्रीवायोहिताः ये भूतानामधिपतयो विशिखासक्तवर्धिनः ये अन्नेषु विद्यन्ति पात्रेषु दिवतो जनाने ये पथां प्रतिरक्षकैरवृदायुभिरः ये तीर्थानि प्रचरन्ति सृगापन्तो दिशङ्गिरः य एतावन्तश्च भूयागं सत्सदिशो रुद्राभितस्थिरे एषागं सहस्रयोजने भगवानि नमस्ते नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्ये शापन्नं वातो वर्षमिषमस्तेभ्यो वरप्रातीर्दश दक्षिणादशपुरीतीर्दशो दीतीर्दशोर्वास्तेभ्यो नमस्ते यो प्रलयन्तु तेन विष्णोयुक्ततोऽप्येष्टितं भोजम्भेर्धामि हर नमः पार्वतीपदे हर हर महादेव ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् ये ते सहस्रविजं पाशानुत्यो मत्याजहन्तवे तानि यज्ञस्य नायिता सर्वानवयामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो भावे स्थानं समर्पयामि ॐ नमशक्तिपूजां करिष्ये ॐ वामायै नमः ॐ ज्येष्ठायै नमः ॐ रौद्रै नमः ॐ काल्यै नमः ॐ कलविकलन्यै नमः ॐ बलविकलन्यै नमः ॐ बलप्रमथन्यै नमः ॐ मनोन्मन्यै नमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवचं शुद्धं त्वामद्य परमेश्वर अरण्यामि हव्याशं मूर्त्यामावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुध सवाहन सपरिवार सर्वालङ्कारभूषित श्री साम्बसदाशिवमूर्तये नमः ॐ भूर्भुवस्वरों आवाहयामि आवाहितो भव संस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवगुण्ठितो भव अमृतीकरणो भव व्याप्तो भव सुप्रसन्नो भव वरदो भव क्षमस्व सान्निध्यं कुरु ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेव ऋषिः पङ्क्तिष्ठन्दः सदाशिवरुद्रो देवता बिभ्रतोर्भिः कुठारं मृगमभजवरो सुप्रसन्नो महेशः नालालङ्कारदीप्तं सरसिजनिलजो व्याघ्रतरं मात्तवासाः ध्येयो मुक्तापरागामृतरसकलिता त्रिप्रभपञ्चवक्त्रः रक्षः कोटिनकोटिघटिततुहिनरोच्चिष्कलोत्तुङ्गमूलिः ॐ लं पृथिव्यात्मनेमगन्धमुप्यामि आकाशात्मनेम पुष्पमुप्यामि यं वायुवात्मनेम धूममुप्यामि अमवदात्मनैवेद्यमुप्यामि संसोमात्मनेम ताम्बूलं समर्पयामि गन्धारिभुजोपचारितं भोज्यसकलाराधनैस्वर्तितमस्तु द्वादशनां पूजां करिष्ये ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासदे नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्ववां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्रा नमः कालाय नमः नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो ब्रह्मणाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्त्रुद्ररूपेभ्यः साम्प्रदायमूर्तये
दाशगोत्रेर्नमः श्रीमन्महागणाधीशाय नमः धूपमाघ्रापयामि दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्सहिता देवता तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ठम् अमृती भव सत्यं दत्तेन परिषञ्जामि साम्बसदाशोमुत्रे नमः श्रीमन्महागणाधीशाय इदं नालिकेरखण्डं च राजगुडं च कदलीफलन्दमहानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्मरे स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ यानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरक्षितां मध्ये देवदानीयं समर्पयामि श्रीरामसदाशिवमूर्तये नमः समर्पित लालगुडञ्च अलिखेरगणञ्च कदलीफलन्दमहानैवेद्यं विसर्जयामि तृप्तिरस्तु चण्डेश्वराय नमः तृप्तिरस्तु अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने योगः ॐ आशा अस्ते जञ्जतमानोऽसौ आयुराशा अस्ते सुप्रजास्त्वमाशा अस्ते सजातमस्यामाशा अस्ते जनजन देव एकः मङ्गलनीराजदीपं दर्शयामि यो वेदादोस्परः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिरे अस्य परस्य महेश्वरः मङ्गलनीराजदीपं दर्शयामि ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निकाय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि यानि च पापानि धर्मान् प्रकृतार्थ तानि तानि नश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्मात्मं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल प्रदक्षिणनमस्कारादि सर्वोपचारपूजा समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः
लंबोदराज नमः विकटाज नमः विघ्नराजाज नमः गणाधिपाज नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचंद्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि आवाहित समस्तदेवताभ्यो नमः प्रसन्नपूजां प्रसन्नार्घ्यं समर्पयामि यस्य प्रत्याजनामुक्त्या पूजायज्ञक्रियादिषु न्यूनं सम्पूर्णदान्यादि सद्यो वन्दे तमच्युतम् अनेन प्रातःकाले जागृत इतः पूर्वं प्राणबुद्धिरेह धर्माधिकारतः जाग्रत्स्वप्नवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण शिष्टा यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु अनेन प्रातःकाले मङ्गलशिवाराधनकर्मणः श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणं भवतु ॐ इडादे बभूर्मनुयज्ञनेर्बृहस्पतिरुक्था मदानिषगं सषद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मामागिगं सेर्मधुमनिश्चे मधुजनिश्चे मधुवक्ष्यामि मधुपदिश्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु ॐ शान्तिः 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 हरिः ॐ